व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि सुट्कात् पूर्वः इति सूत्रस्य व्याख्यानं चलति। अद्य एतस्मात् सूत्रात् अग्रे अपाच्चतुष्पाच्चकनिष्वालेखने अपरस्परः क्रियासातत्ये गोष्पदं सेवितासेवितप्रमाणेषु एतेषां सूत्राणां व्याख्यानं यथासमयं भवितुमर्हति। अद्य विचारः प्रवर्तते सुट्कात् पूर्वः इति सूत्रे यत् यः सुट्कात् पूर्वः भवति तत्र केचन दोषाः अपि सम्भाविताः भवन्ति। अतः तद्विषयेपि विचारः अस्माभिः करणीयः। अतएव अत्र भाष्यकारः वदति यदि पुनः अयं शुट्कात् पूर्वान्तः क्रियते, अर्थात् पूर्वान्तः क्रियते इत्युक्ते अन्त्यस्य अवयवः भवति। पूर्वान्तः अर्थात् पूर्वस्य अन्त्यावयवः भवति इत्यर्थः। तर्हि अत्र का हानिः इति तत्र विषयः वर्तते। तद्विषये वार्तिककारः कथयति कात् पूर्वान्तः इति चेत् रुविधि प्रतिषेधः। कात् पूर्वान्तः हि चेत् अर्थात् कात् पूर्वान्तः उच्यते अर्थात् ककारात् पूर्वं भवति किन्तु अन्त्यस्य तत्र तस्य अन्त्यावयवः भवति पूर्वस्य। चेत् रुः कश्चित् विधेयः कश्चित् प्रतिषेध्यः। कश्चित् रुः विधेयः भवति कश्चित् प्रतिषेध्यः भवति। यथा संस्कर्ता इत्यत्र समधन कर्ता इत्यत्र षुडागमे सति समधनस्कर्ता भवति। अत्र चेत् पूर्वस्य समः अयं सुट् तस्य अन्त्यावयवः स्यात् तर्हि समः सुटि इति सूत्रेण सुटि परे समः मकारस्य रुः स्यात् इति न भवितुमर्हति। समः सुट् स्यात्। यतो हि समः इत्युक्ते यदा पूर्वान्तः स्यात् सः तर्हि यदागमा तद्गुणीभूता तद्ग्रहेण गृह्यन्ते इति रीत्या अत्र संस इति स्वरूपं समः स्यात्। तर्हि सकारस्य सैव स्थाने अत्र रुः स्यात्, मकारस्य स्थाने न भवेत्। अतः संस्कर्ता इत्यस्य सिद्धिर्न भवितुमर्हति इति प्रथमः दोषः। समो विधेयः सुटः प्रतिषेध्यः। तो समः विधेयः अत्र रुः भवति, सुटः प्रतिषेध्यः। शुटि सति अत्र प्रतिषेधः स्यात्। एतद्विषये अत्र कैयटः किञ्चित् कथयति। समः सुखी इत्युच्यमाने
संभक्तत्वा सुखः पौर्वापर्याभावात् सकार से रुत्वम न स्यात्। अर्थात अत्र पूर्वान्तत्वं कथं सुटः भवितुमर्हेत् इति पूर्वं प्रश्नः। तस्मिन् समये अत्र समः सुट् इत्यस्य स्थाने क्षमतां तत्र शुट्कात् पूर्वः इत्यत्र सुक्कात् पूर्वः इति तत्र स्वरूपं स्यात्। कात् पूर्वः सुक् भवति इत्युक्ते कित्वात् अन्त्यावयवः भवति पूर्वस्य, तदा अत्र संस्कृत इत्यत्र दोषः। समः अत्र रुविधेयः भवति, अत्र सुटः प्रतिषेध्यः स्यात्। यतो हि अत्र समः सुखित्युच्यमाने संभक्तत्वा सुखः पौर्वापर्याभावात् सकारस्य रुत्वं न प्राप्नोति। सुखस्तु पदान्तत्वात् उत्तुप्रसंगः, अत्र पदान्तत्वात् अत्र रुत्वप्रसंगः स्यात्। एवञ्च अत्र किं करणीयम्? एतस्य विषये समाधानं वक्ति भाष्यकारः समस्तावन्न विधेयः। अर्थात् अत्र समः अत्र रुविधानम् अत्र न भवति। समः तावन्न विधेयः कथं वक्ष्यत्येतत् सम्पुङ्कानां सत्वं रुत्विधौ हि अनिष्टप्रसंगः स्यात्। अतः अत्र दोषः भवेत्। तदा उच्यते अत्र सम्पुङ्कानाम् इति सत्वं भवति, रुत्वविधौ हि अनिष्टप्रसंगः स्यात्। अतः तत्र समः तत्र रुत्वं न विधेयः भवति। तदा उच्यते सुटश्चापि न प्रतिषेध्यः, अर्थात् सुटः प्रतिषेध्यः न स्यात्, तस्य स्थाने स्यादेव। तदा उच्यते समः सुटि इति द्विसकारकः निर्देशः। अत्र समः सुटि इत्यत्र द्विसकारकः निर्देशः भवति। तेन किं भवति? अत्र सुटि सकारादाविति। किं तात्पर्यं सुटि सकारादाविति इति पंक्तेः? एतस्याः पंक्तेः तात्पर्यं वक्ति कैयटः। सः कथयति यथा नास्याश्रयणेन एतदुच्यते, अर्थात् समः सुट् यदा स्वरूपं भवति तद्विषये एव उच्यते। समः सुट् इति पक्षे अत्र सुखि सकारादौ इति तु वक्तव्यम्। अत्र सुखि सकारादौ इति वक्तव्यम्। सकारादौ सुखि अत्र रुत्वं भवति समः सुटि इत्यनेन सूत्रेण इति तात्पर्यं तस्य भवति। तत्र सकारादित्व विशेषेण अन्यथा अनुपत्या सुखः रुत्वः भावः। सकारादौ सुखि परे यदा एवं उच्यते तदा सकारादित्व विशेषणान्यथानुपत्या चेत् सकारस्य रुत्वं स्यात्, तर्हि सकारादित्वं सुखि न भवेत्। समाद्धेतोः अत्र सुखः रुत्वाभावः सुखः रुत्वं न भवति, तेन समा एव रुत्वं स्यात्। पौर्वापर्यं च श्रुतिकृतम् आश्रयिष्यते। श्रुतिकृतम् अर्थात् अत्र वचन सामर्थ्यात् आश्रयिष्यते। इदं च सम्पुङ्कानामिति वार्तिकारम्भेऽपि एवम् आवश्यकं भवति। अन्यथा तस्यापि शुकि परतः एव प्रवृत्तेः दोषः तादृशः स्यादेव। ये कथयन्ति रुः विधेयः इति वदन्तं प्रति अत्र वार्तिक विरोध प्रदर्शनाय तु सूत्रं विहाय वार्तिकाश्रयणेन अत्र समाहितम् इति तात्पर्यं नागेशः अपि कथितवान्। इति पूर्वान्त विषये दोषः तस्य परिहारस्य अत्र विहितः। अधुना
समः सुट् इत्येव सूत्रमस्तु। सुट् इति समः परस्य ककारस्य भवति। संपरिभ्यां करोतु भूषणे इति सूत्रेण। तेन ककारादित्वस्य शब्दस्य धातुरूपस्य क्रीधातोः संबंधिनः शब्दस्य अत्र सुडागमः। तेन परस्य आद्यवयवा भवति हि सुट्। तदा कश्चन न दोषः इति तत्र परादित्ववादी वदति। तदा उच्यते तत्रापि दोषः वर्तते। परादौ इड गुणप्रसंगः। यदि परादिः इड गुणौ प्राप्नुतः कुत्र यथा संस्कृशिष्ट इत्यत्र। अत्र यदा अत्र सुट् संपूर्वकात् कृशिष्ट इति सिद्धं रूपं समिति उपसर्गः योज्यते। सुडागमे सति संस्कृष्ट इति भवति। अत्र सुट् यदा क्री इत्यस्य परस्य अवयवः स्यात् तर्हि क्री संयोगादिः भवेत्। स्क्री इति सत्स्वरूपं स्यात्। तेन कः दोषः? तत्र दोषः भवति ऋतः संयोगादेर्गुणः इति सूत्रेण अत्र गुणः स्यात्। तेन संस्कर्षिष्ट इति रूपं स्यात्, संस्कृशिष्ट इति रूपं न भवेत् इति अयं दोषः। एवमेव संस्क्रियते इत्यत्रापि। अर्थात् रिङ् शैग् लिङ्क् इति नेत्र रिङ् भवति, रिङ्गागमः क्रीत्य स्थाने रिङ् इत्यादेशः। तेन संस्क्रियते इति भवति। किन्तु अत्र किं स्यात्? अत्रापि संयोगादित्वात् गुणोत्संयोगाद्योर्गुणः इति सूत्रेण अत्र गुणः स्यात् इति अयं दोषः भवति परादित्व स्वीकारेण। तर्हि एवं दृश्यते सुट् चेत् पूर्वान्तः क्रियते तदा रु विधान विषय दोषः। चेत् परादि क्रियते तर्हि संयोगादेर्गुणः इत्यत्र गुण विषयकः आपत्तिः भवति। तो गुण विषयणी आपत्तिः तत्र आयाति। तेन किं करणीयम्? पूर्वान्त स्वीकारेऽपि दोषः, परादि स्वीकारोऽपि दोषः। एवं तर्हि अभक्तः करिष्यते। अयं सुट् न तु पूर्वस्य न च परस्य अवयवः भवति, अभक्तः तिष्ठति। अभक्तः स्वीकारे कः दोषः अथवा न कश्चन दोषः? तदा वार्तिककारः कथयति अभक्ते स्वरे दोषः। यदि अभक्तः क्रियते तर्हि अत्र स्वरः न स्यात्। कः स्वरः न स्यात्? संस्करोति। संस्करोति इत्यत्र सम् इति यः उपसर्गः सः तत्र अव्ययपदम्। फलतः तस्य प्रातिपदिकत्वात् स्वादिकारे च सृति सुबन्तत्वम् आयाति सम् इत्यत्र। तेन अतिङ्गः समः परस्य तिङन्तस्य करोति इत्यस्य सर्वानुदात्तः भवति तिङतिङः इति सूत्रेण। अत्र भक्तः सुट् भवति चेत् तर्हि मध्ये सुटः व्यवधानस्य सत्त्वात् अत्र तिङतिङः इति सूत्रेण संस्करोतीत्र करोति इति भागस्य अत्र निघातस्वरः न भवितुमर्हति। तदा उच्यते अयि भो समः पर्यन्तं धावनं किमर्थं भवता क्रियते? यथा सम इति अतिगन्तं पदं वर्तते तथैव सुट् अपि भवितुमर्हति। तो सुटः अतिङन्तत्वमादाय तस्मात् परस्य करोति इत्यस्य तिङतिङः इति सूत्रेण सर्वानुदात्तत्वं भवितुमर्हति, न कश्चन दोषः इति वदति कश्चन।
ननु चात्र षुडेव अति तदा उच्यते न सुटः परस्य निघातेन भवितव्यम्। भाष्यकार अत्र समादधाति। सुटः परस्य तिगन्तस्य सर्वानुदात्तता न भवितुमर्हति। किं कारणं वर्तते यत्र न भवितुमर्हति? तदा उच्यते अतिङ् इत्यत्र नय समासः अत्र पर्युदासार्थे वर्तते। पर्युदासार्थकः यः नय सः स्वभिन्नस्य स्वसदृशस्य ग्रहणं विदधाति। स्वभिन्नत्वं नाम तिङ् भिन्नत्वं, तत्सदृशत्वं नाम पदत्वेन सुबद्धत्वेन। अत्र अतिङ् इत्यत्र प्रसज्य प्रतिषेधः नास्ति, अपि तु पर्युदासः वर्तते। प्रसज्य प्रतिषेधः चेत् स्यात् तर्हि तस्य अर्थः भवति तत्र यत् पदं यत् तिगन्तं न यत् यत् तत्र तिगन्तं नास्ति, यत् तिगन्तं नास्ति ततः परस्य तिगन्तस्य सर्वानुदात्तता भवति इति तात्पर्यं स्यात्। तेन यथा सम इति तिगन्तं नास्ति तथैव सुट् इत्यपि तिगन्तं नास्ति। फलतः तस्मात् परस्य तिगन्तस्य करोति इति सर्वानुदात्तता स्यात्, किन्तु तथा अत्र नास्ति। अत्र अतिङ् इति पदं तिङ् भिन्न तिङ् सदृशार्थकं वर्तते। तेन तिङ् भिन्नात् तिङ् सदृशः पदात् परं यत् तिगन्तं पदं तत्सर्वानुदात्तत्वं लभते इति सूत्रस्य मुख्यार्थः भवति। अत्र प्रमाणं किं? यत् यः पर्युदासार्थकः नय सः स्वभिन्नस्य स्वसदृशस्य ग्राहकं भवति। उच्यते अत्र एका परिभाषा वर्तते, नैव युक्तमन्य सदृशाधिकरणे तथा ह्यर्थगतिः इति परिभाषा वर्तते। भाष्यकारः कथयति नैव युक्तमन्य सदृशाधिकरणे तथा ह्यर्थगतिः। नय युक्तम् इव युक्तं च अन्यस्मिन् सदृशे कार्यं विज्ञायते तथा ह्यर्थो गम्यते इति परिभाषार्थं वदति भाष्यकारः। अर्थात न युक्तम् यत् पदम् इव युक्तं यत् पदम्, न युक्तम् इव युक्तं च यत् पदम् तत् अन्यस्मिन् सदृशे कार्यं विज्ञायते। अन्यस्मिन् इत्युक्ते स्वभिन्ने, सदृशे इत्यर्थे स्वसदृशे कार्यं विज्ञायते। तेन किं भवति? तथा अर्थस्वीकारे एव लक्ष्य रूप कार्यस्य अर्थस्य सिद्धिः गम्यते इति तात्पर्यः। जय श्री राम। तथा ह्यर्थो गम्यते तस्य तात्पर्यं भाष्यकारः वदति। तद् यथा अत्र दर्शयति, उदाहरणं दर्शयति। अब्राह्मणम् आनय इत्युक्ते ब्राह्मण सदृशं क्षत्रियम् आनयति। यदा कश्चन कथयति अयि भो अत्र एवं भूतं कार्यं वर्धते याग विशेषे यत्र कश्चन अब्राह्मणः आनेतव्यः, तत्र ब्राह्मण भिन्नः ब्राह्मण सदृशः ब्राह्मणस्य अनन्तरं यः श्रेष्ठः सः कः? क्षत्रियः। स क्षत्रियः तत्र आनीयते चेत् अत्र परिभाषार्थकः नय स्वभिन्नस्य स्वसदृशस्य ग्राहकः न स्यात् तर्हि अब्राह्मणमाने इत्युक्ते कमपि पाषाणखण्डम् आनीय सः कथयेत्
एवं अस्माभिः अयम् अब्राह्मणः आनीतः, तेन सर्वे स्वीकरिष्यन्ति अयि वो, यतोहि अयं ब्राह्मणः नास्ति कृत्वा अब्राह्मणः भवति, लोष्ठः पाषाणखण्डः, किन्तु एवं न भवति नासौ इति। अतएव भाष्यकारः कथयति ब्राह्मण सदृशं क्षत्रियम् आनयति न असौ लोष्टम् आनीय कृति भवति। कृति भवति इति कृत्वा तत्र स्वकार्यम् अयं विहितवान् एवं रूपेण सह तत्र कृतकार्यः न भवति इत्यर्थः। एवम् इहापि तिङ् तिङ् इत्यत्र अतिङ् इति प्रतिषेधात् तिङ् भिन्नस्य तिङ् सदृशस्य ग्रहणं भवति। अतएव भाष्यकारः कथयति अन्यस्मात् अतिङ्गः तिङ् सदृशात् कार्यं विज्ञास्यते। तत्र अन्यस्मात् अतिङ्गः अर्थात तिङ्गः भिन्नः तिङ् सदृशः यः वर्तते तस्य ग्रहणं भवति, तत् कार्यं विज्ञास्यते। किञ्च अन्यत् अतिङ् तिङ् सदृशं भवति, यतोहि अत्र कश्चन प्रतियोगितावच्छेदक धर्मः सादृश्यतावच्छेदक धर्मः अपि कश्चन भवेत् नाम सः धर्मः कः, तदा उच्यते अत्र सः धर्मः भवति पदत्वम्। तिङन्ते पदत्वम्। अतः यः यत् तिङ् भिन्नं तिङ् सदृशं तत् किम् अत्र पदत्वधर्मावच्छिन्नः यः वर्तते तस्य ग्रहणं भवति। स च कः? सुबन्तः। सुबन्तस्य ग्रहणं भवति। अतः तिङ् भिन्नं पदं सुबन्तं भवति इति तात्पर्यम्। तो एवं रूपेण अत्र साधितं यत् अत्र शुट् यः वर्तते तस्य अभक्तत्वम् अत्र न स्वीकर्तुं शक्यते, अन्यथा तत्रापि दोषः स्यात्। तर्हि किं करणीयम्? अत्र सुटः अभक्तत्वं स्वीकरणीयं वा पूर्वान्तत्वं वा स्वीकरणीयं, किमत्र करणीयम् इति प्रश्नः भवति अत्र। यद्यपि एतस्य विषये किमपि समाधानं भगवता भाष्यकारेण अत्र न दत्तं, येन ज्ञानं स्यात् यत् सुट् वर्तते तत् पूर्वस्य अन्त्यावयवः परस्य आद्यवयवः आहुषित अभक्तः। एतद्विषये किञ्चित् लिखति कैयटः। तत्र कैयट् ग्रन्थं वयं पश्यामः। स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति परिभाषा नास्ति, कथं तर्हि हलस्वरप्राप्तौ व्यञ्जनम् अविद्यमानवत् भवति। अर्थात हलस्वरप्राप्तौ व्यञ्जनम् अविद्यमानं भवति, किन्तु स्वरविधौ व्यञ्जनं तत्र अच् विषये स्वरविधान विषये तत्र न भवति इत्यर्थः। तदेवम् अभक्तपक्षे स्वरदोषप्रसङ्गात् पराधिसुट् क्रियते। इङ् गुणयोस्तु प्रतिषेधः वक्तव्य एव, अथवा एकाच उपदेशेन दत्ता इत्यतः उपदेशे ग्रहणं संयोगादि इत्यत्र अनुवर्तते। तेन उपदेशे यः संयोगादिः तस्य इड् विधानात् सुट् कृते न भविष्यति। गुणोत्संयोगादि इत्यत्रापि नित्यं छन्दसि इत्यतो नित्यग्रहणात् अनुवृत्त्या नित्यं यः संयोगादि तस्य गुणविधानात् सुट् कृते संयोगादेर् गुणाभावः। तात्पर्यं किम्? तात्पर्यम् इदमेव वर्तते, अत्र यः सुट् वर्तते सः पराधिः भवति। परादित्य स्वीकारे यः दोषः अत्र दत्तः आसीत्, यत् ऋतसंयोगादेः इत्यत्र अत्र ईडागमस्य तत्र स्थितिः स्यात्। एवं संस्कृते तत्र गुणोर्तिसंयोगादि इत्यनेन गुणः प्रसङ्गः स्यात् इति दोषद्वयं तत्र दत्तम् आसीत्। तद्विषये अत्र कैयटः समादधाति यत् अत्र ऋतसंयोगादेः
गुणोत संयोगाद्यो इति सूत्रद्वये अत्र नित्यम इति अनुवर्तते। तेन नित्यः यः संयोगादिः तस्य ततः परस्य तत्र ईडागमः भवति, ततः तस्मिन् परे अत्र संयोगाद्यः अत्र गुणः भवति। एवं रूपेण नित्यं छन्दसि नित्यग्रहणस्य अनुवृत्तिर्भवति। एवं रूपेण अत्र समाहितवान्। अथ च ऋतः संयोगादि इत्यत्र एकाच उपदेशेन दत्तात् इति सूत्रात् उपदेश इत्यस्य अनुवृत्तिर्भवति। तेन उपदेशे यः संयोगादि ततः परस्य ईडागमः भवति बलादिहार्धातुकस्य। एवं रूपेण अत्र चिन्तितम्। तेन एतस्य परादित्वं सिद्ध्यति इति ज्ञायते। तो एवं यद्यपि एतस्य खंडनं विदधाति नागेशः, स कथयति हलोनन्तरः संयोगः इत्यत्र सूत्रे प्रत्येकं संयोग संज्ञा इति पक्षे संहृशिष्ट संह्रियते इत्यत्र अनयोः इडुगुणयोः अनापादन परभाष्य विरोधात् इदं चिन्त्यं तस्मात् वचनमेव शरणम्। अर्थात तादृश वचन सामर्थ्यादेव तत्र भवति इति यत् कल्पनं वर्तते। किन्तु एतत् कथनम् अत्र नागेशस्य उचितं न प्रतीयते। यतो वस्तुतः संयोगादित्वं यत्र नित्यं वर्तते तत्रैव प्रवृत्तेः दर्शनात् यः मध्ये संयोगादि भवति कदाचित् तस्य ग्रहणं न क्रियते एवं वक्तुं शक्यते। अतः वचन सामर्थ्य परिकल्पनापेक्षया अत्र एवं रीत्या समाधाने अधिकं लाघवं वर्तते, सामर्थ्य ग्रहणे दोषः। अतः अत्र नागेशोक्तम् उचितं नास्ति, कैयटोक्तमेव समीचीनं दृश्यते इति वक्तुं शक्यते। अस्तु, एवं एतत् सूत्रस्य व्याख्यानं सम्पन्नं भवति। अग्रे तावत् सूत्रं वर्तते अपात् चतुष्पात् छकुनिष्वालेखने इति सूत्रं वर्तते। एतस्य सूत्रस्य विषये पूर्वं विचारयामः यत् काशिकाकारः कथं व्याख्याति सूत्रम् इदम्। काशिकाकारः कथयति किरतौ लवने इति सूत्रात् अत्र क्री धातुः अत्र अनुवृत्तिर्भवति। तेन अपात् उत्तरस्मिन् किरतौ चतुष्पाशकिनिषु यत् आलेखनं तस्मिन् विषये शुट् कात् पूर्वः भवति। अर्थात अप इत्यस्मात् उत्तरम या उत्तरम तत्र यः क्री धातु यस्य किरति किरतः किरन्ति इति रूपं चलति। अत्र तुदादिगणीयः यः क्री धातु तस्मात् पूर्वं षुडागमः भवति। यथा अपस्किरते वृषभो हृष्टः। अत्र कस्य ग्रहणं भवति, कस्मिन् अर्थे तत्र स्यात् तदा उच्यते चतुष्पाशकिनिष् यत् आलेखनं तस्मिन् विषये भवति। अपस्किरते वृषभः इत्यत्र वृषभः चतुष्पात् वर्तते, अतः तत्र भवति। एवं अपस्किरते कुक्कुटो भक्ष्यार्थी, अत्र कुक्कुटः शकुनी अर्थात पक्षी भवति। फलतः अत्रापि षुडागमः क्रियते। अपस्किरते श्व आश्रयार्थी, आश्रयार्थी इत्यत्र अपस्किरते अत्र श्व इत्यपि चतुष्पात् भवति, अतः अत्रापि भवति। अर्थात आलिख्य विक्षेपति इत्यर्थः, एवं तस्य तात्पर्यं जायते। चतुष्पात् शकुनिषु इति किम्? अत्र चतुष्पात् शकुनिषु विषये एव अत्र अपात् परस्य क्री धातोः अत्र षुडागमः भवति। किमर्थम् एतदुक्तं वर्तते? तदा उच्यते एवं चेत् अत्र बन्धः न स्यात्, तर्हि अपस्किरते क्षमताम् अपकिरति देवदत्तः, अत्रापि षुडागमः स्यात्।
किन्तु अत्र द्विपाद भवति देवदत्तः समाध्येतुः अपः अत्र परस्य किरति इत्यस्य सुडागमः न भवति अनेन सूत्रेण। अग्रे तावत् एकं वार्तिकं वर्तते हर्षजीविकाकुलायकरणेष्विति वाच्यम्, अर्थात केवलं चतुष्पाद शकुनि विषय एव न भवति, चतुष्पाद शकुनि हर्ष जीविका कुलाय करणेषु एतेषु अर्थे भवति। तेन अत्र इह माभूत अपस्किरति श्वा ओदन पिंडम आशितः अत्र न भवति। कथम? अत्र हर्षार्थेपि नास्ति जीविकार्थेपि नास्ति, न तु कुलायकरणे वर्तते, अतः अत्र न भवति। हर्ष जीविका कुलायकरणे स्वेव कीर्तेः आत्मनेपदस्य उपसंख्यानम्, हर्षार्थे जीविकार्थे कुलायकरणार्थे एव क्री धातोः आत्मनेपदस्य नियमनं भवति, तद्भिन्नेन भवति इत्यर्थः। एवम् एतस्य सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण विहितम्। भाष्यकारः अत्र किं विचारयति? भाष्यकारः तद्वार्तिकमेव अत्र प्रस्तौति। किरतेः हर्ष जीविका कुलायकरणेषु अर्थात क्री धातोः हर्षार्थे जीविकार्थे कुलायकरणे विषये अत्र अपः परस्य क्री धातोः अत्र सुडागमः भवति। तेन अपस्किरते वृषो हृष्टः, अत्र चतुष्पाद विषये अपस्किरते कुक्कुटो भक्षार्थी, अत्र शकुनि विषये अपस्किरते श्व आश्रयार्थी, अत्र चतुष्पाद विषये अपस्किरते वृषो हृष्टः, अत्र हर्ष विषयः आगतः। अपस्किरते कुक्कुटो भक्ष्यार्थी, अत्र जीविका विषयः आगतः। अपस्किरते श्व आश्रयार्थी, अत्र कुलायकरण विषयः आगतः। एवं रीत्या एतस्य व्याख्यानम् अत्र विहितं। तत्र वार्तिककार भाष्यकाराभ्याम् अग्रे तावत् अपरं सूत्रं वर्तते अपरस्पराः क्रियासातत्ये। अपरस्पराः क्रियासातत्ये इति सूत्रस्य तात्पर्यं वदति काशिकाकारः। अपरस्पराः इति सुट् निपात्यते। अपरस्पराः इत्यत्र सुडागमः भवति। कथं? निपातनात्। किमपि सूत्रं सुट् विधायकं नास्ति। एतदपि यत् सूत्रं वर्तते तत् निपातनात् सुट् कार्यं विदधाति। अपरस्पराः इति सुट् निपात्यते क्रियासातत्ये गम्यमाने। यदा क्रियासातत्यं गम्यमानं भवति, अपरस्पराः सार्थाः गच्छन्ति, तो अपरस्पराः सार्थाः गच्छन्ति इत्यत्र सहैव गच्छन्ति, सन्ततम् अविच्छेदेन गच्छन्ति इत्यर्थः। मध्ये न विरमन्ति इति तात्पर्यं जायते। क्रियासातत्ये इति किम्? अपरपराः सार्थाः गच्छन्ति, अपरे च सकृदेव गच्छन्ति इत्यर्थः। अपरे सकृत् एकवारमेव गच्छन्ति, अन्ये परस्परः सार्थाः गच्छन्ति इति भवति। तो एवं अग्रे तावत् वदति काशिकाकारः क्रियासातत्ये इति किम्? क्रियासातत्ये इत्यस्य किं तात्पर्यं वर्तते? तदा उच्यते अपरपराः सार्थाः गच्छन्ति, अपरे परे च सकृदेव गच्छन्ति, एकवारं गच्छन्ति, निरन्तरं न गच्छन्ति यथा। नात्र गमनस्य सातत्य प्रबन्धः विवक्षितः। प्रश्नः भवति, भवान् सातत्ये इति कथयति, ये सातत्ये इति किम्? किं तात्पर्यं सातत्ये इत्यस्य? किमिदं सातत्यम् इति? तदा उच्यते अत्र सतत इति शब्दात् अत्र किं भवति? अत्र
क्रिया सातत्यं क्रियायाः नैरन्तर्यम् अपर्वासार्थः गच्छन्ति अत्र नैरन्तर्यं नास्ति अपि तु एकवारमेव गच्छन्ति अपरे परे च सकृदेव गच्छन्ति अतः क्रिया सातत्यं न भवति इत्यर्थः। तदा पुनः प्रश्नः भवति कथं सततं सातत्यं किं स्वरूपं भवति। उच्यते समस्तते विकल्पेन मकारलोपः विधीयते अर्थात समास इत्यत्रापि यह सम शब्दः वर्तते तस्य सम शब्दादेव सतत इति शब्दः सिद्ध्यते। एवं अग्रे तावत् भवति विचारः कथं समस्तते विकल्पेन मकारलोपः विधीयते। समस्त इति स्वीकारे अत्र किं जायते मकारलोपः सम इत्यत्र भवति तेन सततम् इति शब्दः निष्पद्यते। अतएव अत्र एकं श्लोकवार्तिकं भवति लुम्पेदवश्यमः कृत्ते तुङ्काम मनसोरपि समोवाहिततयोर्मांसस्य पचि युड्घयोः। अत्र एतस्य तात्पर्यं किम् अस्ति श्लोकवार्तिकस्य तदा उच्यते एतस्य अर्थविषये अर्थात लुम्पेद अवश्यमः कृत्ते तुङ्काम मनसोरपि। अत्र तत्र अन्त्यः लुम्पेद अवश्यमः कृत्ये तुङ्का मननसोरपि। तो एवं एतस्य विषयः अत्र समागतः यत् तुम इति वृत्तभंगभया तत्र षष्ठी न कृता भवति। तुम प्रत्ययान्तस्य अन्त्यं लुम्पेत् कामनसो शब्दयोः परतः तत्र भवति। कर्तुं कामः अस्य इति कर्तुकामः अत्र मकारस्य लोपो भवति। कर्तुं मनः अस्य इति कर्तुमनः अत्र मकारस्य लोपो भवति। तुमपि अत्रोपसंख्यायते तुम इत्यस्यापि उपसंख्यानं भवति। तेन अक्रियोपपदत्वात् इति तत्र कथितम्। एवं रूपेण एतस्य इत्थमत्र भवति। अग्रे अत्रैव अत्र उच्यते यत् घञ् युय् तत्र युटि घञ् च परतः यः पचिः तस्मिन् अत्र युङ् घयोः इति विषये अत्र अग्रे चिन्तनं भवति। तो एवं युङ् घयोः इत्यस्य किं तात्पर्यं युटि घञ् च परतः यः पच धातुः तस्मिन् विषये एतत् कार्यं भवति। एवं रूपेण अत्र एतस्य व्याख्यानम् अत्र करोति। तावत् काशिकाकारः भाष्यकारः अत्र विषये कथयति किमिदं सातत्य क्रियासत्य सातत्यं नाम किम्। भाष्यकारः पूर्वं तत्र प्रत्ययस्य यः अर्थः अत्र सातत्य इत्यत्र शङ् प्रत्ययस्य तस्य विषये अत्र उच्यते सन्ततस्य भावः सातत्यं गुणवचन ब्राह्मणादिभ्यः इत्यनेन शङ् प्रत्ययः यद्येवं सातत्ये इति भवितव्यम्। तत्र एवं न कृत्वा स्वीयया तत्र वर्तते स्थितिः परम्परा वा तया रीत्या अत्र विचारः भवति।
किदम सातत्यम संततस्य भावः सातत्यम अत्र भावार्थे अत्र शे प्रत्ययः यद्येवं सान्तत्ये इति भवितव्यं सान्तत्ये इति स्वरूपं स्यात् अत्र नुमागमः स्यात् तदा उच्यते समोहिततयोर्वा लोपः समोहिततयोर्वा लोपः इति लोपः वक्तव्यः संहितं सहितं संततं सततम् एवं रूपेण तत्र लोपः करणीयः सम तुमनोः कामे सम इत्यत्र मकारः यः वर्तते सः सन्तुमनोः कामे लोपः वक्तव्यः सम एवं तुमुन इत्यनयोः कामे तो एवं अग्रे तावत् अत्र उच्यते यत् सन्तुमनोः कामे सम तुमनोः कामे लोपः वक्तव्यः अर्थात समिति मकारस्य तुमनिति मकारस्य च लोपः भवति कामे काम शब्दे परे तेन समकाम्यते इति सकामः भोक्तुं काम्यते इति भोक्तुकामः अत्र भवति सर्वत्र मकारस्य लोपः मनसि चेत् वक्तव्यम् मनसि विषयेपि मकारस्य लोपः भवति तेन सम्यक् मनः इति सम्मनः सौमनः एवं भोक्तु मनः अत्रापि भवति अवश्यमः कृत्ये अत्र अपरं वार्तिकं भवति अवश्यमः कृत्ये लोपो वक्तव्यः अवश्य इति शब्देपि अत्र यः मकारः तस्य लोपः भवति तत्र किं भवति एतद्विषये उच्यते अवश्यमः कृत्ये कृत्य विषये कृत्य प्रत्ययान्त विषयेत्यर्थः अवश्यम इत्यत्र मकारस्य लोपो भवति तेन अवश्यमः कृत्ये लोपो वक्तव्यः अवश्यभाव्यम् इति स्वरूपं जायते अग्रे तावत् वार्तिकं सूत्रं भवति गोष्पदं सेविता सेवित प्रमाणेषु इति सूत्रं वर्तते यस्य विषये वयं श्वः विचारं कर्ता स्मः अद्य अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।